नारायणीयम् दशकम् 86 साल्वो भैष्मी विवाहे यदुबलविदितश्चन्द्रचूडाभिमानम् विन्दन् सौभम् समायी त्वयि वसति कुरुम् स्वत्पुरीमभ्यभाङ्क्षीत् प्रद्युम्नस्तम् निरुन्धन् निखिलयदुभटैर्यग्रहीदुग्रवीर्यम् तस्यामाद्यम् ध्युमन्तम् व्यजनि च समरः सप्तविंशत्यहान्तः तावत्त्वम् रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यम् सौभेशम् तम् न्यरुन्धा स च किल गदया शारङ्गमभ्रंशयत्ते मायाजातम् व्यहिंसी दपितव पुरतस्तत्त्वयापि क्षणार्थम् नाज्ञायीत्याहुरेके तदिदमवमतम् व्यास एव न्यषेधीत् क्षिप्त्वा सौभम् गदा चूर्णितमुदकनिधौ मङ्क्षु साल्वेऽपि चक्रे नोत्कृत्ते दन्तवक्त्रः प्रसभमभिपतन्नभ्य मुञ्चद्गदान्ते कौमोदक्याहतोऽसावपि सुकृतनिधिश्चैद्यवत् प्रापदैक्यम् सर्वेषामेष पूर्वम् त्वयि धृतमनसाम् मोक्षणार्थोऽवतारः त्वय्यायाते अथ जाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृथाश्चेलमालामनन्ता अन्नान्तप्राप्तशर्वांशजमुनिचकित द्रौपदी चिन्तितोऽथ प्राप्तः शाकानमश्नन् मुनिगणमकृथास्तृप्तिमन्तम् वनान्ते युद्धोद्योगेऽथ मन्त्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दूत्यकृत्पाण्डवार्थम् भीष्मद्रोणादिमान्ये तव खलु वचनेऽधिकृते कौरवेण व्याहुन्वन् विश्वरूपम् मुनिसदसि पुरीम् क्षोभयित्वा गतो भूः जिष्णोस्त्वम् कृष्णसूतः खलु समरमुखे बन्धुगाते दयालुम् खिन्नम् तम् वीक्ष्य वीरम् किमिदमयि सखे नित्य एकोऽयमात्मा को वध्यः कोऽत्रहन्ता तदिह वधभियम् प्रोज्यमय्यर्पितात्मा धर्म्यम् युद्धम् चरेति प्रकृतिमनयथा दर्शयन् विश्वरूपम् भक्तोत्तंसेऽथ भीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यम् नित्यम् विभिन्दत्ययुतसमधिकम् प्राप्तसादे च पार्थे निःशस्त्रत्वप्रतिज्ञाम् विजहदरिवरम् धारयन् क्रोधशाली वाधावन् प्राञ्जलिम् तम् नतशिरसमथो वीक्ष्य मोदादपागाः युद्धो द्रोणस्य हस्ति स्थिररणभगदत्तेरितम् वैष्णवास्त्रम् वक्षस्याधत्तचक्रस्थगितरविमहाः प्रार्दयत् सिन्धुराजम् नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलम् वृत्तमौळिम् तत्रापि पार्थम् किमिव न हि भवान् पाण्डवानामकार्षीत् युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमुच्छन् अप्रत्युत्थाय सूतक्षयकृदथ सुतम् तत्पदे कल्पयित्वा यज्ञज्ञम् वल्कलम् पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमम् वीक्ष्य यातः पुरीन्ते संसुप्तद्रौपदेयक्षपणहतधियम् द्रौणिमेत्यत्वदुक्त्या तन्मुक्तम् ब्राह्ममस्त्रम् समहृतविजयो मौळिरत्नम् च जह्रे उच्छित्यै पाण्डवानाम् पुनरपि च विशत्युत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाश्चक्रपाणिर्विभोत्वम् धर्मौगम् धर्मसूनोरभिदधदखिलम् छन्दमृत्युः स भीष्मः त्वाम् पश्यन् भक्तिपूर्णैव हि सपदि ययौ निष्कलब्रह्मभूयम् संयाज्याथाश्वमेधैस्त्रिभिरतिमहितैर्धर्मजम् पूर्णकामम् सम्प्राप्तो द्वारकाम् त्वम् पवनपुरपते पाहि माम् सर्वरोगात् श्रीहरये नमः।